ओम श्रीमद्भागवत महापुराण नवम स्कंद अथ द्वाविंशोध्याय श्रीशुक उवाच मित्रेयुश्च दिवो दासाच्यवनस्तत्सुतो नृप सुदास स देवोऽथ सोमको जन्तु जन्मकृत तस्य पुत्र शतं तेषां यवीयान् पृषतः सुतः द्रुपदो द्रौपदी तस्य धृष्टद्युम्नादयः सुतः धृष्टद्युम्ना धृष्टकेतुर्भार्म्यः पञ्चालका इमे योजमीढसुतो हन्यऋक्षसंवरणस्ततः तपत्यां सूर्यकन्यायां कुरुक्षेत्रपतिः कुरुः परीक्षितसुधनुर्जन्नुर्निषध्वा निषध्वाश्वः कुरोः सुतः सुहोत्रोऽभूत् सुधनुषश्च्यवनोऽथ ततः कृति वसुस्तस्य परिचरो बृहद्रथ सुमुखास्ततः कुशाम्ब मत्स्य प्रत्यग्र चेदिपाद्याश्च चेदिपः बृहद्रथात् कुशाग्रोऽभू दृषभस्तस्य तत्सुतः यज्ञे सत्यहितोपत्यं पुष्पवांस्तत्सुतो जहु अन्यस्यां चापि भार्यायां सकले द्वे बृहद्रथात् ते मात्रा बहिरुत् सृष्टे जरया चाभिसन्धिते जीव जीवेति क्रीडन्त्या जरासन्धो भवत्सुतः ततश्च सहदेवो भूत सोमापिर्यसुतस्रवः परीक्षिदनपत्योऽभूत् सुरथो नाम जाह्नवः ततो विदुरथस्तस्मात् सार्वभौमस्ततो भवत् जयसेनस्तत्तनयो राधिको तो युतो ह्यभूत् ततश्च क्रोधनस्तस्मात् देवातिथिरमुष्य च ऋषस्तस्य दिलीपोऽभूत् प्रतीपस्तस्य चात्मजः देवापि सन्तनुस्तस्य बालिक इति चात्मजः पितृराज्यं परित्यज्य देवापिस्तुवनं गतः अभवच्छन्तनु राजा प्राङ्महाविषसङ्गितः यमिं कराभ्यां स्पृशति जीर्णं यौवनमेति सः शान्तिमाप्नोति चैवाग्र्यां कर्मणा तेन सन्तनुः समाद्वादश तद्राज्ये नववर्ष यदा विभो सन्तनुर्ब्राह्मणैरुक्तः परिवेतायमग्रभोग राज्यं देह्यग्रजायासु पुरराष्ट्रविवृद्धये एव मुक्तो द्विजैर्ज्येष्ठं छन्दयामाशुषो ब्रवीत् तन्मन्त्रिप्रहितैर्विप्रैर्वेदाद् बिभ्रंसितो गिरा वेदबाधातिबादान् वै तदा देवो बवर्षः देवापिर्योगमास्थाय कलापग्रममाश्रितः सोमवंशे कलौ नष्टे कृतादौ स्थापयिष्यति बालिकात् सोमदत्तोभूर्भूरिभूरिश्रवास्ततः सलश्च सन्तनोरासीत् गङ्गायां भीष्मात्मवान् सर्वधर्मविदां श्रेष्ठो महाभागवतः कविः वीरयुथाग्रणीर्येण रामोऽपि युधित्वसितः सन्तनोर्दासकन्यायां यज्ञे चित्राङ्गदः सुतः विचित्रवीर्यश्चावरजो नाम्ना चित्राङ्गदो हतः यस्यां पराशरात् साक्षाद्दवतीर्णो हरेः कला वेदगुप्तो मुनिः कृष्णो यतोहमिदमध्यमगां हित्वा श्वशिष्यान् पैलादिन् भगवान् बालरायणः मह्यं पुत्राय शान्ताय परं गुह्यमिदं जगौ विचित्रवीर्योऽथोवाह काशीराजसुते बलात् स्वयंवरादुपानीते अम्बिकाम्बालिके उभे तयोरा शक्तहृदयो गृहीतो यस्मणामृतः क्षेत्रे प्रदर्श्य वै भ्रातुर्मात्रोक्तो बादरायणः धृतराष्ट्रं च पाण्डुं च विदुरं चाप्यजि जनद गान्धार्यां धृतराष्ट्रस्य यज्ञे पुत्रशतं नृप तत्र दुर्योधनो ज्येष्ठो दुःशला चापि कन्यका शापान्मयथुनरुद्धस्य पाण्डुः कुन्त्यां महारथः जाता धर्मानिलेन्द्रेभ्यो युधिष्ठिरमुखाश्रयः नकुलः सहदेवश्च नकुलः सहदेवश्च माद्र्यां नासत्यदाश्रयः द्रौपद्यां पञ्चपञ्चभ्यः पुत्रास्ते पितरो भवन् युधिष्ठिरात् प्रतिविन्ध्य सुतसेनो वृकोदरात् अर्जुना सुतकीर्तिस्तु शतानेकस्तु नाकुलिः सहदेव सुतो राजन् सुतकर्मा तथा परे युधिष्ठिरात् पौरव्यां देवकोऽथ कठोत्कचः भीमसेनाधिडिम्बायां काल्यां सर्वगतस्ततः सहदेवात् सुहोत्रं तु विजया सुत पार्वती करेणुमत्यां नकुलो निरमित्रं तथार्जुनः इरावन्तमुलूप्यां वै सुतायां बभ्रुवाहनं मणिपुरपतेः सोऽपि तत्पुत्रः पुत्रिका सुतः तव तातः सुभद्रायामभिमन्युरजायत सर्वातिरथजिद्वीर उत्तरायां ततो भवान् परीक्षीणेषु कुरुषु द्रोणेर्ब्रह्मास्त्रतेजसा त्वं च कृष्णानुभावेन सजीवो मोचितोऽन्तकात् तवे मे तनयास्तात् जनमे जयपूर्वकः सुतसेनो भीमसेन उग्रसेनश्च वीर्यवान्
जनमे जयस्तम विदित्वा तक्षकान् निधनं गतं सर्पान् वै सर्पयागा गाग्नौ सहोष्यति तरुषान्वितः कावशेयं पुरोधाय तुरं तुरगमे धयात् समन्तात् पृथिवीं सर्वां जित्वा यक्षति ताध्वरे तस्य पुत्रः शतानिगो याज्ञबल्क्यात्रयीं पठन् अस्त्रज्ञानं क्रियाज्ञानं शौनकात् परम परमेष्यति सहस्रानिकस्तत्पुत्रस्ततश्चैवाश्वमेधयः असीम कृष्णस्तस्यापि नेमिचक्रस्तुतसुतः गजाभये हृते नद्या कौशाम्ब्यां साधु वत्स्यति उक्तस्ततश्चित्ररथस्तस्मात् कविरथासुतः तस्माच्च वृषिमांस्तस्य सुषेणोऽथ महीपतिः सुनीथस्तस्य भविता नृचक्षुर्यत् सुखै सुखी नलः परिप्लवः सुतस्तस्मान् मेधावी सुनयात्मजः नृपं जयस्ततो दूर्वस्तिमिस्तस्मात् जनिष्यति तिमेर्बृहद्रथस्तस्मात् शतानिकः सुदासजः शतानिका दूर्दमनस्तस्यापत्यं बही नरः दण्डपाणिर्निमिस्तस्य क्षेमको भविता नृपः ब्रह्मक्षत्रस्य वै प्रोक्तो वंशो देवर्षि सत्कृतः क्षेमकं प्राप्य राजानं संस्थां प्राप्स्यति वै कलौ त अथ मागध राजानो भवितारो वदामि ते भविता सहदेवस्य मार्जारीर्यच्छ्रुत श्रुतश्रवः ततो युतायुस्तस्यापि निरमित्रोऽथ तत्सुतः सुनक्षत्रः सुनक्षत्रात् बृहत्सेनोऽथ कर्मजिद् ततः श्रुतं ततः श्रितञ्जयात् विप्रः शुचिस्तस्य भविष्यति क्षेमोऽथ सुव्रतस्तस्मात् धर्मसूत्रः समस्ततः द्युमत्सेनोऽथ सुमतिः सुबलो जनिता ततः सुनीथः सत्यजिदथ विश्वजिद्यद्रिपुञ्जयः बारहद्रथाश्च भूपाला भाव्यः सहस्रवत्सरम् इति श्रीमद्भागवते महापुराणे नवमस्कन्धे द्वाविंशोऽध्याय श्रीहरये नमः श्रीकृष्णगोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिहेऽपि वस्वामितमेत देव गोविन्द दामोदर माधवेति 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 अथ त्रयोविंशोऽध्यायः श्रीशुक उवाच अनो सभा नरश्चक्षु परोक्षश्च त्रयः सुता सभा नरा काल नरः सृञ्जयस्तत्सुतास्ततः जनमेजयस्तस्य पुत्रो महाशीलो महामनः उशी नरस्थितिक्षुश्च महामनसात्मजो शिबिर्वनः समीर्दक्ष शिमिर्वनः समीर्दक्षश्चत्वारो शीनरात्मजः वृषादर्भ सुवीरश्च मद्रः कैकेय आत्मजः शिवेश्चत्वार एवासंस्थितिक्षुश्च ऋषद्रथः ततो हेमोऽथ सुतपा बलिः सुतपसो भवद् अङ्गभङ्गकलिङ्गाद्यः सुमःपुण्ड्रान्ध्रसंहिताः जगिरे दीर्घतमसो बलेः क्षेत्रे महीक्षितः चक्रुः सुनाम्ना विषयान् षडिमान् प्राचकांस्तते खनपानोऽङ्गतो जज्ञे तस्माद्दीविरथस्ततः सुतो धर्मरथो यस्य जज्ञे चित्ररथो प्रजाः रोमपाद इति ख्यातः तस्मै दशरथः सखा शान्तां स्वकन्यां प्राय च दृश्यशृङ्ग उवाहतां देवे वर्षति यं राम आनन्युर्हरिणे सुतं नाट्यसङ्गीतवादितैर्विभ्रमालिङ्गनारहणैः शतुराज्ञो न पत्यस्य निरुपेष्टिं मरुत्वतः प्रजामदादशरथो येन लेभे प्रजाः प्रजाः चतुरङ्गो रोमपादात् पृथुलाक्षस्तुतः सुतः बृहद्रथो बृहद्कर्मा बृहद्भानुस्ततः सुतः आद्याद् बृहन्मनस्तस्माद् जयद्रथ उदाहृतः विजयस्तस्य सम्भूत्यं ततो धृतिरजायत ततो धृतपतस्तस्य सत्कर्माधिरयस्त धीरथस्ततः योऽसौ गङ्गातटे क्रीडन् मञ्जुषान्तर्गतं शिशुं कुन्त्यापविद्धं कानीन मनपत्यो करोत् सुतं विशेषेण सुतस्तस्य कर्णस्य जगति पतेः द्रुह्योश्च तनयो बभ्रु सेतुस्तस्यात्मजस्ततः आरब्धस्तस्य गान्धारस्तस्य धर्मस्ततो धृतः धृतस्य दुर्मनास्तस्मात् प्रचेताः प्राचेत संशतं मृच्छाधिपतयो भुवन् नुदीचिं दिशमाश्रितः पूर्वशोश्च सुतो वन्यैर्भर्गोऽथ भानुमान् त्रिभानुस्तत्सुतोऽस्यापि करन्धम उदारधिः मरुतस्तत्सुतो पुत्रः पुत्रं पौरवमन्वभृद् मन्वभूत् दुष्यन्तः स पुनर्भेजे स्वंवंशं राज्यकामुकः यातिर्ज्येष्ठपुत्रस्य यदुर्वंशं नरर्षभ वर्णयामि महापुण्यं सर्वपापहरं नृणां यदुर्वंशं नरः श्रुत्वा सर्वपाप हि प्रमुच्यते।
यत्रावतीर्णो भगवान् परमात्मा नराकृतिः यदो सहस्रजित् क्रोष्ठ नलो रिपुरिते सुता चत्वारः शुनवस्तत्र शतजित् प्रथमात्मजः महाहयो वेणुहयो हयेयस्येति तत्सुतः धर्मस्तु हयेयसुतो नेत्रः कुन्तेः पिता ततः सोहञ्जीरभवत् कुन्तेर्महिष्मान् भद्रसेनकः दुर्मदो भद्रसेनस्य धनकः कृतवीर्यशुः कृताग्निः कृतपरमा च कृतौजा धनकात्मजः अर्जुनः कृतवीर्यस्य सप्तद्वीपेश्वरो भव दत्तात्रेयाधरे रंसात् प्राप्तयोगमहागुणः ननूनं कार्तवीर्यस्य गतिं यास्यन्ति पार्थिवाः यज्ञदानतपोयोग श्रुतवीर्यजयादिभिः पञ्चाशीतिसहस्राणि हव्याहतबलः समः अनष्टवित्तस्मरणो बुभुजे क्षेय षड्वशो तस्य पुत्रसहस्रेषु पञ्चैवोर्वरितामृधे जयध्वजः सुरसेनो वृषभो मधुरूर्जितः जयध्वजा तालजङ्ग तस्य पुत्रशतं त्वभोत् क्षत्रं यत्तालजङ्गाख्य मौर्वतेजोपसंहृतं तेषां ज्येष्ठो वीतिहोत्रो वृष्णिपुत्रो मधो स्मृतः तस्य पुत्रशतं त्वासीत् वृष्णिज्येष्ठं यतः कुलं माधवा वृष्णयो राजन् यादवाश्चेति संहितः यदुपुत्रस्य च कोष्ठो पुत्रो वृजिन्नवांस्ततः स्वाहिस्ततो ऋषे कुर्वै तस्य चित्ररथास्ततः शशबिन्दुर्महायोगी महाभोजो महानभोद चतुर्दशमहारत्न शक्रवर्ति पराजितः तस्य पत्नीसहस्राणां दशानां सुमहायशः दशलक्षसहस्राणि पुत्राणां ताश्वजी जनद तेषां तु षट्प्रधानानां पृथुश्रवश च आत्मजः धर्मो नामो सनातस्य हयमेधशतस्य याड् तत्सुतो रुचकस्तस्य पञ्चासन्नात्मजः शृणु पुरुजिद्रुक्मरुक्मेषु पृथुज्यामघसंहितः ज्यामघस्त्वत्म प्रजोऽप्यन्यां भार्यां सव्यापतिर्भयात् नाविन्दच्छत्रुभवनात् भोज्यां कन्यामहर्षित् रथस्थां तां निरीक्ष्याः सव्यापतिममर्षिता केयं कुहकमत्स्थानं रथमारोपितेति वै स्नुषा त्ववेत्यभिहिते स्मयन्ति पतिम ब्रवीद् अहं वन्ध्या सपत्नी च स्नुषा मे युज्यते कथं जनयिष्यसियं राज्ञी तस्येयमुपयुज्यते अन्वमोदन्त तद्विश्वे देवः पितर एव च शैव्या गर्भमधात् काले कुमारं शुशुभे शुभं सविदर्भ इति प्रोक्त उपयेमे स्नुषां सतीम् इति श्रीमद्भारती महाप्राणि नमस्कन्ति यद्वंशानुगुणनेत्रयवंशोऽध्याय श्रीहरये नमः श्रीशुक उवाच तस्यां विदर्भो जनयत् पुत्रो नाम्ना कुशक्रथौ तृतीयं रोमपादं च विदर्भकुलनन्दनं रोमपादसुतो बभ्रो कृतिरजायत उशिकस्तात् सुतास्तस्मात् चेदिश्चैद्यादयो नृप क्रथस्य कुन्तिः पुत्रोऽभू दृष्टिस्तस्याथ निर्वृतिः ततो दशार्हो नाम्नाभूत् तस्य व्योमः सुतस्ततः जीमूतो विकृतिस्तस्य यस्य भीमरथः सुतः ततो नवरथः पुत्रो जातो दशरथस्ततः करम्भीशकुनिः पुत्रो देवरातस्तदात्मजः देवक्षत्रस्तस्य मधु कुरुवसादनोः पुरुहोत्रस्त्वनो पुत्र स्तस्यायुः सातुतस्ततः भजमानो भजिर्दिव्यो विष्णुर्देवाभिध्वन्धकः सात्व तस्य सुतः सप्त महाबोधश्च मारिष भजमानस्य निम्लोचिः किङ्किणो दृष्टिरेव च एकस्यामात्मजः पत्न्या मन्यस्यां च त्रयः सुताः शताजि च सहस्राजि दयुताजिदिति प्रभो बभ्रुर्देवावृतसुतस्तयोः श्लोकौ पठन्त्यमु यथैव शृणुमो दूरात् सम्पश्यामस्तथान्तिकात् बभ्रुश्रेष्ठो मनुष्याणां देवैर्देवावृतसमः पुरुषः पञ्चषष्टिश्च षट्सहस्राणि चाष्ट च यो मृतत्वमनुप्राप्ता बभ्रुर्देवावृधादपि महाभोजोऽपि धर्मात्मा भोजा आसंस्तदन्वये वृष्णिः सुमित्रः पुत्रोऽभू द्युधाजि च परन्तप शिनिस्तस्यान्न मित्रस्य निम्नो भूदनमित्रतः शत्राजितः प्रसेनश्च निम्नस्याः प्यासतुः सुतौ अनमित्रसुतो योऽन्यः शिनिस्तस्याथ सात्यकः युधानः सात्यकीर्वै जयस्तस्य कुणिस्ततः युगन्धरो न मित्रस्य वृष्णिः पुत्रो परस्ततः स्वफल्कश्चित्ररथस्य गान्धिन्यां च स्वफल्कतः अक्रूरप्रमुखा आसन् पुत्रा द्वादश विसुतः आसङ्गः सारमेयश्च मृदुरो मृदुविधिगिरिः धर्मवृद्धः सुकर्मा च क्षेत्रोपेक्षोरिमर्दनः शत्रुगुणो गन्धमादश प्रतिभावश्च द्वादश तेषां श्वसा
शुचि ईराख्या द्वाव क्रूर सुता भवि देव भानुपदेव तथा चित्ररथात्मज पृथुर्विदुरथा अयोध्याश्च बहवो वृष्णिनंदन कुकुरो भजमानश्च शुचिः कम्बल बर्हिश कुकुरस्य सुतो बह्निर्विलोमा तनयस्ततः कपोतरोमा तस्यानुः सखायेश च तुम्बुरोः अन्धकोद्युन्दुभिस्तस्य दरिद्योतः पुनर्वसुः तस्याहुकश्चाहुकी च कन्या चैवाहुकात्मजौ देवकश्चोग्रसेनश्च चत्वारो देवकात्मजः देवभानुपदेवश्च सुदेवो देववर्धनः तेषां स्वसारः सप्तासन् धृतदेवादयो नृप शान्तिदेव देवोपदेवा च श्रीदेवा देवरक्षिता सह देवा देवकी च वसुदेव उवाहताः कंसः सुनामान्यग्रोध कङ्कः शङ्कुः सुहोस्तथा राष्ट्रपालोऽथ श्रेष्ठिश्च तुष्टिमानोग्रसेनयः कंसा कंसवती कङ्का शूरभो राष्ट्रपालिका उग्रसेन दुहितरो वसुदेवानुजस्त्रियः शूरो विदुरथा दासीत् भजमानसुतस्ततः शिनिस्तस्मात् स्वयं भोजो हृदि कस्तत् सुतो मतः देवबाहो शतधनुः कृतवर्मेति तत्सुतः देवमिरस्य शूरस्य मारिषा नाम पत्न्यभोत् तस्यां सजनयामास दशपुत्रा नकलमसान् वसुदेवं देवभागं देवश्रवसमानकं सृञ्जयं श्यामकं कङ्कं समेकं वत्सकं मृगं देवदुन्दुभयो नेदुरानकायेश जन्मनि वसुदेवं हरेः स्थानं वदन्त्यानकदुन्दुभिं पृथा च श्रुतदेवा च श्रुतकीर्तिः श्रुतश्रवः राजाधिदेवी च एतेषां भगिन्यः पञ्चकन्यकः कुन्ते सख्युः पिता शूरो ह्य पुत्रस्य पृथा मदात् साप दुर्वासो विद्यां देवहूतिं प्रतोषितात् तस्या वीर्यपरीक्षार्थ मा जुहाव रविं शुचिं तदैवोपागतं देवं वीक्ष्य विस्मितमानसा प्रत्ययार्थं प्रयुक्ता मे यदि याहि देव क्षमस्व मे अमोघं दशनं देवी आधत्से त्वयि चात्मजं योनिर्यथा न दुष्येत् कर्ताहं तेषु मध्ये मे इति तस्यां स आधाय गर्भं सूर्यो दिवं गतः सद्यः कुमारः संयज्ञे द्वितीय इव भास्करः त्वं सात्य जन्मदीतोये कृच्छ्राल्लोकस्य बिभ्यति प्रपितामहस्तामुवाह पाण्डुर्वै सत्यविक्रमः श्रुतदेवां तु कारुषो वृद्धशर्मा समग्रहेत् यस्यामभूदन्तवक्र ऋषि सप्तो दिने दिते सुतः कैकेयो धृष्टकेतुश्च श्रुतकीर्तिमविन्दत सन्तर्दनादयस्तस्यां पञ्चाशन् कैकया सुतः राजाधिदेव्या मावन्त्यौ जयसेनो जनिष्ठः दमघोषश्चेदि राजा श्रुतस्रवसमग्रहेत् शिशुपालसुतस्तस्याः कथितस्तस्य सम्भवः देवभागस्य कंसायां चित्रकेतु बृहद्बलौ कंसवत्यां देवश्रवसः सुवीर इषुमांस्तथा कङ्काया मानका जातः सत्यजित् पुरुजित् तथा सृजयो राष्ट्रपाल्यां च वृषदुर्मर्षणादिकान् हरिकेश हिरण्याक्षौ शूरभूम्यांश्च श्यामकः मिश्रकेश्याः मप्सरसि वृकादिन् वत्सकस्तथा तक्षपुष्करशालादिन् दुर्वार्ष्यां मृका दधे सुमित्राजुनपालादिन् शमिका तु सुदामिनी कङ्कश्च कणिकायां वै ऋतधाम जया भवि पौरवीरोहिणी भद्रा मदिरा रोचना इला देवकी प्रमुखा आसन् पत्न्या आनकदुन्दुवे बलं गदं सारणं च दुर्मदं विपुलं ध्रुवं वसुदेवस्तु रोहिण्यां कृतादीनुदपादयत् सुभद्रो भद्रवाहश्च दुर्मदो भद्र एव च पौरव्यास्तनया हेते भूताद्या द्वादश भवन् नन्दोपनन्दकृतक शूराद्या मदिरात्मजा कौसल्या केशिनं त्वेक मसुतकुलनन्दनं रोचनाया मतो जाता हस्तहेमाङ्गदादयः इलाया मुरुबल्लकारी न्यदुमुख्या नजी जनद विपृष्ठो धृतदेवाय मेक आनकदुन्दुवेः शान्तिदेवात्मजा राजन् श्रम प्रतिसुतादयः राजानः कल्पवर्षाद्या उपदेवासुतादश वसुहंस सुशुभं साद्याः श्रीदेवायास्तु सरसुताः देवरक्षितया लब्धा नवचात्र गदादयः वसुदेव सुता नष्टा बाधधे सहदेवया पुरुविश्रुत मुख्यांस्तु साक्षात् धर्मो वसुनिव वसुदेवस्तु देवज्ञा मष्टपुत्रा जनि मष्टपुत्रा न जी जनत
कीर्तिमन्तं कीर्तिमन्तं सुषेणं च भद्रसेनम् उदारधे ऋजुं संवर्धनं भद्रं शङ्कर्षण महेश्वरम् अष्टमस्तु तयोरासीत् स्वयमेव हरिः किल सुभद्रा च महाभागा तव राजन् पितामहे यदा यदेह धर्मस्य क्षयो वृद्धिश्च पाप्मनः तदा तु भगवान् स आत्मानं सृजते हरिः न यस्य जन्मनो हेतुः कर्मणो वा महीयते आत्ममायां विनेशस्य परस्य द्रष्टुरात्मनः यन्माया चेष्टितं पुंसः स्थित्युत्पत्तिपया यहि अनुग्रहस्तन्निवृत्ते अनुग्रहस्तन्निवृत्तेरात्मलाभाय चेष्यते अक्षोहिणीनां पतिभिरसुरैर्निपलाञ्छनैः भुव आक्रम्यमाणाय अभाराय कृतोद्यमः कर्माणि परिमेयाणि मनसापि सुरेश्वरैः सशङ्कर्षणसक्रे भगवान् मधुसूदनः कलौ जनिष्यमाणानां दुःखशोक तमोनुदम् अनुग्रहाय भक्तानां सुपुण्यं व्यतनोद्यशः यस्मिन् सत्कर्ण पीयूषे यशस्तीर्थपरे सकृत् श्रोत्राञ्जलिरूप अस्पृश्य धुनुते कर्मवासनां भोजवृष्ण्यन्धकमधु सुरसेन दशार्हकैः श्लाघनीयहितः शश्वत् कुरु जय पाण्डुवे स्निग्धस्मितेक्षितोदारैर्वाक्यैर्विक्रमलीलया निर्लोकं रमयामास मूर्त्या सर्वाङ्गरम्यया यस्याननं मकरकुण्डलचारुकर्ण भ्राजत्कपोलशुभगं सविलासहासं नित्योत्सवं न तत्रिपुर नित्योत्सवं न तत्रिपुरदृशिभिः पिबन्त्यो नार्यो नरासमुदितः कुपिता निमेष जातो गत पितृगृहात् व्रज मेधितार्थो हत्वा रिपुंसुतशतानि कृतो रुदारः उत्पाद्यतेषु पुरुषः कर्तुभिः समीजे आत्मानमात्मनिगमं प्रथयन् जनेषु पृथिव्या सवै गुरुभरं क्षपयन् कुरुणा मन्तसमुत कलिना युधि भूपचम्बः दृष्ट्या विधूय विजये जयमुद्विघोष्य प्रोच्योद्धवाय च परं समधा प्रोच्योद्धवाय च परं समगात् स्वधाम इति श्रीमद्वादि महापुराणे वैयासिक्यां पारमंश्यां संहितायाम् अष्टादश सहस्र्यां नवमस्कन्धे श्रीसूर्य सोमवंशानुकीर्तने यदुवंशानुवर्णनं नाम चतुर्विंशोऽध्यायः श्रीहरये नमः समाप्तस्तायं नवमस्कन्धः श्रीकृष्ण गोविंद हरे मुरारे हे नाथ नारायण वासुदेव जिहे पिब स्वामित देव गोविंद दामोदर माधवेति गोविंद गोविंद हरे मुरारे गोविंद गोविंद मुकुंद कृष्ण गोविंद गोविंद रथांग पाणि गोविंद दामोदर माधवेति जय जय श्री राधे श्याम राधे कृष्ण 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 राधे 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 श्याम राधे श्याम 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 राधे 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 कृष्ण राधे कृष्ण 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 राधे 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 श्याम राधे श्याम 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 राधे राधे बोलिए श्री सच्चिदानंद भगवान की जय सीता रामचंद्र भगवान की जय श्री राधा कृष्ण भगवान की जय श्रीमद्भागवत महापुराण की जय श्रीधर स्वामी महाराज की जय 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 श्री राधे श्याम सदाशिव महाराज की जय रेणा देवी की जय ऋषिकेश भगवान की जय मालिका देवी की जय कुशेश्वर भगवान की जय अजिमा देवी की जय राष्ट्रदेव पशुपतिनाथ की जय भागवती गंगा की जय गुहेश्वरी माता की जय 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 श्री राधे श्याम हर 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 महादेव
Chan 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 ch